हरे ओम श्री गुरुभ्यो नमः। श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। हरे ओम। अथ श्री सूक्तम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवहज्जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रेत्मा देवी जुषदां कांसोऽस्मितां हिरण्यप्राकारामाद्राज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तमायान्तरायाश्च बाह्या अलक्ष्मीः उपैतमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमूर्तिं ददातु मे ह्यप्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधमसमर्थिं च सर्वानिर्नद मे गृहात् गन्धद्वारां दरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकोतिं वाचः सच्चमशीमहे पशूनागं रूपमन्नस्य मयश्रेयतां यशः कर्धवेन प्रजा भूत्वा मयसम्भवकर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चक्लीतवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आद्रां यक्करणीं ज्येष्ठीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावहज्जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्।